दक्षिणामूर्तिवर्णमाला स्तोत्रम्। ओमित्येतद्यस्य बुधैर्नाम गृहीतं यद्भासेदं भाति समस्तं वियदादि यस्याज्ञातस्वस्वपदस्था विधिमुख्या सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नम्राङ्गाणां भक्तिमतां यः पुरुषार्थान् दत्त्वा क्षिप्रं हन्ति च तत्सर्वविपत्तेः। पादाम्भोजाधस्तनितापस्मृतिमीशं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मोहध्वस्त्यैवैणिकवैयासिकिमुख्याः संविन्मुद्रा पुस्तकवीणाक्षगुणान्यम्। हस्ताम्भोजैर्बिभ्रतमाराधितवन्तः सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। भद्रारूढं भद्रतमाराधयितॄणां भक्ते श्रद्धापूर्वकमीशं प्रणमन्ति। आदित्यायं वाञ्छितसिद्ध्यै करुणाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। गर्भान्तस्था प्राणिनये ते भवपाश छेदे दक्षं निश्चितवन्तः शरणं यम्। आराध्याङ्घ्रे प्रस्फुरदं भोरुहयुग्मं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। वक्त्रं धन्याः संसृतिवाद्धेरतिमात्रा भीताः सन्तः पूर्णशशाङ्कद्युतियस्य। सेवन्ते ध्यासेनमनन्तं वटमूलं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। तेजस्तोमैरङ्गदसंघटितभास्व माणिक्योत्थैर्भासितविश्वोरुचिरैर्यः। तेजोमूर्तिं खानिलतेजप्रमुखाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। दध्याज्यादिद्रव्यककर्माण्यखिलानि त्यक्त्वा काङ्क्षां कर्मफलेष्वत्र करोति। यज्ञिज्ञासारूपफलार्थे क्षितिदेव सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। क्षिप्रं लोकेयं भजमानः पृथुपुण्यः प्रध्वस्ताधिप्रोज्झितसंश्रुत्यखिलात्तिः। प्रत्यद्भूतं ब्रह्म परं संरमतेय सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नानेत्येवं यन्मुनुमध्यस्थितवर्णा भक्ता काले वर्णगृहीत्यै प्रजपन्तः। मोदन्ते सम्प्राप्तसमस्तश्रुतितन्त्रा सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मूर्तेश्छाया निश्चितमन्दाकिनीकुन्द प्रालेयाम्भोराशिसुधाभूतिसुरेभा यस्याभ्राभाः सविधौ दक्षशिरोधे सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। तप्तस्वर्णच्छायजटाजूटकटाः प्रोद्यद्विजेवल्लिविराजत्
सशृङ्गं यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मत्तो मारो यस्य ललाटाक्षि भवाग्नि स्फोजत्केलप्रोषितभस्मीकृतदेहः तद्भस्मासेद्यस्य सुजातपटवास स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। यम्भोरासौ संश्रुतिरूपे लुठतां तत् पारं गन्तुं यत्पदभक्ते दृढनौका सर्वाराध्यं सर्वगमानन्दपयोधिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मेधावी स्यादिन्दुवतं संहृतवीणं कर्पूराभं पुस्तकहस्तं कमलाक्षं चित्ते ध्यायं यस्य वपुध्राग्निमिषाथं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। धाम्नां धाम प्रौढरुचीनां परमं यत् सूर्यादीनां यस्य सहेतु जगदादेः एतव्यानो यस्य न सर्वेश्वरमेट्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। प्रत्याहारप्राणनिरोधादिसमर्थै भक्त्यैतान्तैः संयुतचित्तैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरयाय स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। ज्ञांसि भूतान् प्राणिनयेतान् फलदात चित्तान्तस्थः प्रेरयते स्वे सकलेऽपि कृत्ये देव प्राक्तनकर्मानुसरसं स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। प्रज्ञामात्रं प्रापितसंविन्निजभक्तं प्राणाक्षादे प्रेरयितारं प्रणवार्थं प्राहुः प्राज्ञायं विदितानुश्रवतत्वा स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। यस्याज्ञानादेव नृणां संसृतिबोधो यस्य ज्ञानादेव विमोक्षो भवति ते स्पष्टं ब्रूते वेदशिरोदेशिकमाद्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। छन्ने विद्यारूपपटेनैव च विश्वं यत्राध्यस्तं जीवपरेशत्वमपेदं भानोर्भानुष्वम्भुवदस्ताखिलभेदं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। स्वापस्वप्नौ जाग्रदवस्थापि न यत्र प्राणश्चेत सर्वगतो यः सकलात्मा कोटि
सा भूरे कुर्यादेशिकसम्राट् परमात्मा। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ श्रीदक्षिणामूर्तिवर्णमालास्तोत्रम्। ओमित्येतद्यस्य बुधैर्नाम गृहीतं यद्भासेदं भाति समस्तं वियदादि यस्याज्ञातस्वस्वपदस्था विधिमुख्या सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नम्राङ्गाणां भक्तिमतां यः पुरुषार्थान् दत्त्वा क्षिप्रं हन्ति च तत्सर्वविपत्तेः। पादाम्भोजाधस्तनितापस्मृतिमीशं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मोहध्वस्त्यैवैणिकवैयासिकिमुख्याः संविन्मुद्रा पुस्तकवीणाक्षगुणान्यम्। हस्ताम्भोजैर्बिभ्रतमाराधितवन्तः सम्प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। भद्रारूढं भद्रदमाराधयितॄणां भक्ते श्रद्धापूर्वकमीशं प्रणमन्ति। आदित्यायं वाञ्छितसिद्ध्यै करुणाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। गर्भान्तस्था प्राणिनये ते भवपाश छेदे दक्षं निश्चितवन्तः शरणं यम्। आराध्याङ्घ्रे प्रस्फुरदम्भोरुहयुग्मं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। वक्त्रं धन्याः संसृतिवाद्धेरतिमात्रा भीता सन्तः पूर्णशशाङ्कद्युतियस्य। सेवन्ते ध्यासेनमनन्तं वटमूलं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। तेजस्तोमैरङ्गदसङ्घटितभास्व माणिक्योत्थैर्भासितविश्वोरुचिरैर्यः। तेजोमूर्तिं खानिलतेजप्रमुखाब्धिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। दध्याज्यादिद्रव्यककर्माण्यखिलानि त्यक्त्वा काङ्क्षां कर्मफलेष्वत्र करोति। यज्ञिज्ञासारूपफलार्थेक्षितिदेव तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। क्षिप्रं लोकेऽयं भजमानः पृथुपुण्यः प्रध्वस्ताधिप्रोज्झितसंश्रुत्यखिलात्तिः। प्रत्यद्भूतं ब्रह्म परं संरमतेय तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। नानेत्येवं यन्मुनुमध्यस्थितवर्णा भक्ता काले वर्णगृहीत्यै प्रजपन्तः। मोदन्ते सम्प्राप्तसमस्तश्रुतितन्त्रा तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि। मूर्तेश्छाया निश्चितमन्दा
प्रत्यञ्चं दक्षिणवक्त्रं कलयामि तप्तस्वर्णच्छायजटाजूटकटाः प्रोद्यद्विजे वल्लिविराजत्सुरसिन्धुं नित्यं सूक्ष्मं नित्यनिरस्ताखिलदोषं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि येन ज्ञातेनैव समस्तं विदितं स्यात् यस्मादन्यद्वस्तु जगत्यां शशशृङ्गं यं प्राप्तानां नास्ति परं प्राप्यमनादिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मत्तो मारो यस्य ललाटाक्षि भवाग्नि स्फोजत्केलप्रोषितभस्मीकृतदेहः तद्भस्मासेद्यस्य सुजातपटवास स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि यम्भोरासौ संश्रुतिरूपे लुठतान्त पारं गन्तुं यत्पदभक्ते दृढनौका सर्वाराध्यं सर्वगमानन्दपयोधिं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि मेधावी स्यादिन्दुवतं संहृतवीणं कर्पूराभं पुस्तकहस्तं कमलाक्षं चित्ते ध्यायन् यस्य वपुध्राग्निमिषाथं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि धाम्नां धामप्रौढरुचीनां परमं यत् सूर्यादीनां यस्य सहेतो जगदादेः एतव्यानो यस्य न सर्वेश्वरमेत्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रत्याहारप्राणनिरोधादिसमर्थै भक्त्यैतान्तैः संयुतचित्तैर्यतमानैः स्वात्मत्वेन ज्ञायत एव त्वरयाय स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि ज्ञांसि भूतान् प्राणिनयेतान् फलदात चित्तान्तस्थ प्रेरयते स्वे सकलेऽपि कृत्ये देव प्राक्तनकर्मानुसरसं स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि प्रज्ञामात्रं प्रापितसंवेन्निजभक्तं प्राणाक्षादे प्रेरयितारं प्रणवार्थं प्राहुः प्राज्ञायं विदितानुश्रवतत्वा स्तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि यस्याज्ञानादेव नृणां संसृतिबोधो यस्य ज्ञानादेव विमोक्षो भवति ते स्पष्टं ब्रूते वेदशिरोदेशिकमाद्यं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि छन्ने विद्यारूपपटेनैव च विश्वं यत्राध्यस्तं जीवपरेशत्वमपेदं भानोर्भानुष्वम्भुवदस्ताखिलभेदं तं प्रत्यञ्चं दक्षिणवक्त्रं कलयामि
श्रीमच्छङ्कर भगवत्पादाचार्य